दीप प्रार्थना। शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोस्तुते। दिव्या दिव्या दीपत्कार कानी कुंडले मोतीहार दिव्याला पाहून नमस्कार। दिवा लावला देवांपाशी उजेड पडला तुळशी पाशी माझा नमस्कार सर्व देवांपाशी। ये गे लक्ष्मी बैस गे बाजे आमुचे घर तुला साजे। तिळाचे तेल कापसाची वात दिवा जळो मध्यान्हात। घरातली इडापिडा बाहेर जाओ बाहेरची लक्ष्मी घरात येवो। घरच्या सर्वांना उदंड आयुष्य लाभो। दीपज्योती परब्रह्म दीपज्योती जनार्दन दीपो हरतु मे पापं संध्या दीप नमोस्तुते। अधिराजा महाराजा वनराजा वनस्पती इष्टदर्शनम् इष्टान्नं शत्रूणाञ्च पराभवम्। मूले तो ब्रह्मरूपाय मध्ये तो विष्णुरूपिणः अग्रतः शिवरूपाय अश्वत्थाय नमो नमः। दीपपूजन मंत्र। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा
सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्।
गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहानं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं
तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव
दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा सर्वकामप्रदो भव दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम् गृहानं मत्कृतां पूजा
सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव। दीपसूर्याग्निरूपस्त्वं तेजसः तेज उत्तमम्। गृहाणं मत्कृतां पूजा सर्वकामप्रदो भव।